तो जो भाषा आता है, जो आता है, अस्माकं अहं जानामि संस्कृतभाषायाम्, अहं जानामि, वदामि, अहं वदामि, गायामि, क्रीडामि, रोदामि संस्कृतभाषायां, सर्वेषां भाषायां मधुरस्य संस्कृतभाषायाम् अस्ति। भवान् सर्व मम एककृपा विनति, किं विनति, किं सूचनमस्ति? संस्कृतभाषायां गृहमध्ये वदत् पासिटिव् वैब्रेशन्, भूकम्पनम् आगति, कम्पनं, कम्पनी कालु गृहमध्ये, भवान् गृहे मन्दिरमस्ति, तत्र किं मन्दिरमध्ये संस्कृतश्लोकायां वदति, शुक्लाम्बरधरं विष्णुं शशिवर्णं प्रसन्नवदनं ध्यायेत् सकलविद्यां, ये सर्वे संस्कृतभाषायाम् अस्ति। विवाहसमये मन्त्रं संस्कृतभाषायाम् अस्ति। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणे। सर्वेषां भाषायां मधुरायां संस्कृतभाषायाम् अस्ति। मम विनति किं? प्रत्येकम् आत्मज्ञानं प्राप्तायां संस्कृतभाषा। किम् आत्मभाषा? आत्मभाषा संस्कृतभाषा, देवनागरी भाषा संस्कृतभाषा। कोऽपि न जानामि। मम षट् कक्षायां केन्द्रीयविद्यालयाम् अहं पठामि। षट् कक्षायां 6th स्टैण्डर्ड् 6ನೇ तरगतिः अन्ते संस्कृतं। भवान् अक्षरं संस्कृतभाषायां किं मधुरः भाषा अस्ति, किं मम अस्माकं गुरुमहोदयः विजयशेखरभारतीयस्य उपनयनं स्थानम् अहं गतवान्। हंसलादिं गतवर्षे भवानपि आगतवान् वा? कोऽपि न महोदयः। तत्र सर्वेषां तस्य माता पितामह 4 ಜನರೇಷನ್ಸ್, 4 ತಲೆಮಾರುಗಳು ಅಲ್ಲಿ ಮಹೋದಯ ಗುರುಗಳು ಹೆಸರು ಕೂಡ ಇಲ್ಲ. 4 ಜನರೇಷನ್ಸ್ ಪರಂಪರಾ, ಚತುರ್ಥ ಪರಂಪರಾ संस्कृत भाषा सर्वेषां मम समीचीनं। किम् आश्चर्यचकितवान्, किं सर्वेषां महोदयः, तस्य भ्रातुः, तस्य मामः, मातुलस्य वर्गः, पुत्रस्य वर्गः, सर्वेषां वर्गः सर्वेषां परिवारसमेत संस्कृतभाषायां अहम् अन्तिमदिने मम तत्र आगतवान्। बहु दुःखितवान् अस्ति। एतत् महोदयमपि दुःखितवान्, अहमपि दुःखितवान्। अहं किं बेङ्गलूरुनगरे मायानगरे आगतवान्। अहं चिन्तयामि, किं सरलभाषा अस्ति न वा? किं सरलभाषा? भवतः नाम किं? भवत्याः नाम किं? भवतः नाम किं? भवत्याः नाम स्त्रीलिङ्गः, भवत्याः नाम, भवतः। सर्वेषां भगवद्गीता भागवता